वदनं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घ घ घ घ घटितं घर्झरं घोरनादं खं कं कं कालपाशं धृक् धृक् धृकितं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालम्। लं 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 वदन्तं ललितं दीर्घजिह्वाकरालं।